නමෝ නමः. මම නම පාරමි. අද අහම් මම දිනචර්යා විෂය වක්පමිච්චාමි. My purpose of creating a Sanskrit vlog is to promote and raise awareness about the Sanskrit language. अद्य शुक्रवारः. अहं पञ्चवादने उत्तिष्ठामि. तदनन्तरं मुखं प्रक्षालयित्वा दन्तधावनं करोमि. तथैव स्नानं करोमि. अनन्तरं बुद्धं वन्दामि. पश्चात् 7:30 प्रातराशम् अनुभवं करोमि. ततः दुग्धं च पिबामि. 8 विश्वविद्यालयं गच्छामि. तथैव 4 गृहम् आगत्वा 4:30 चायपानं पिबामि. अहं सायङ्काले अध्ययनं करोमि. अहं किञ्चित् कालं दूरदर्शनं पश्यामि. अहं रात्रिभोजनम् अनुभवं करोमि. पुनः अहं किञ्चित् कालम् अध्ययनं करोमि. अहं 11 शयनं करोमि. Thank you so much watching my Sanskrit vlog.